श्रीसप्तश्लोकी दुर्गाकवचस्तोत्रमन्त्रस्य शिव उवाच देवी त्वं भक्तसुलभे सर्वकार्यविदायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूही यज्ञताः देव्युवाच तृणुदेव प्रवश्यामि कलो सर्वेष्टसाधनं मया तैरेव स्नेहेनाप्यम्बा स्तुती प्रकाश्यते विनियोगाः ॐ अस्य श्रीदुर्गासप्तश्लोके स्तोत्रमन्त्रस्य ऋषिः अनुष्टुपछन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवता श्रीदुर्गाप्रीत्यर्थसप्तश्लोकी दुर्गापाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवती सः बलाद्दाकृष्यमोहाय महामाया प्रयच्छती दुर्गे स्मृता हर्षि भीतिमशेषजन्तोः स्वस्थे स्मृता मतीमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणीकात्वदन्य सर्वोपकारकरणाय सदार्दचित्ताः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते चरणाङ्गतदिनार्थपरित्राणपरायणे सर्वस्यार्थी हरे देवी नारायणी नमोऽस्तु ते सर्वस्वरूपे सर्वेशे समन्विते भये भयस्त्राहीनो देवी दुर्गे देवी नमोऽस्तु ते रोगान् शेषानपहंसीः तुष्टा रुष्टा ऊकामान् सकलान्भीष्टान् वामाचितानां न विपन्नराणाम् माश्रिता हयाश्रयतां प्रयन्तीः सर्वा बाधा प्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यमस्य द्वैरीविनाशनम् इति श्रीसत्तश्लोकी दुर्गाकवचूर्णम् आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद